श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः ससन्न्यासी च योगी च न निरग्निर्न चाक्रियः श्रीभगवानुवाच अनाश्रितः कर्मफलं अनाश्रितः कर्मफलं कार्यं कर्म करोति यः कार्यं कर्म करोति यः ससन्न्यासी च योगी च ससन्न्यासी च योगी च न निरग्निर्न चाक्रियः न निरग्निर्न चाक्रियः श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः ससन्न्यासी च योगी च न निरग्निर्न चाक्रियः